श्रीगणेशाय नमः। अथ श्री शनिस्तोत्रम्। ॐ शनैश्चरः स्वधाकारे छायाभूसूर्यनन्दनः मार्तण्डजो यमः सौरिः पङ्गुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णो जनद्युते द्वादशैस्तानि नामानि त्रिसन्ध्यं यः पठेन्नरः तस्य पीडां न चैवाहं करिष्यामि न संशयः गोचरे जन्मलग्ने च वाप्स्वन्तर्दशासु च। ॐ अस्य श्री राहुस्तोत्रमहामन्त्रस्य वामदेव ऋषिः अनुष्टुप् छन्दः राहुर्देवता राहुप्रसाद सिद्ध्यर्थे पाठे विनियोगः। कश्यप उवाच शृण्वन्तु मुनयः सर्वे राहुप्रीति करं स्तवं सर्वरोगप्रशमनं विषभीति हरं परं सर्वसम्पत्करं चैव गुह्यमेतदनुत्तमम् आदरेण प्रवक्ष्यामि श्रूयतामवधानतः। राहु सूर्यरिपुश्चैव विषज्वाले भयाननः सुधांशुवैरिः श्यामात्मा विष्णुचक्राहितो बले भुजगेशस्तीक्ष्णदष्टः क्रूरकर्मा ग्रहाधिपः द्वादशैस्तानि नामानि नित्यं यो नियतः पठेत् जपत्वा तु प्रतिमां रम्यां शीशजां मासु सुस्थितां नीलैर्गन्धाक्षतः पुष्पैः भक्त्या सम्पूज्य यत्नतः विधिना वह्निमादाय दुर्वान्नाज्याहुतिः क्रमात् तन्मन्त्रेणैव जुहुयात् यावदष्टोत्तरं शतम् उत वैवं भक्तिमान् राहुं प्रार्थयेत् ग्रहनायकं सर्वापद्वी निवृत्त्यर्थं प्राञ्जलिः प्रणतो नरः। राहु करालवदन रविचन्द्र भयङ्कर तमोरूप नमस्तुभ्यं प्रसादं कुरु सर्वदा। सिंहिकासुत सूर्यारे सिद्धगन्धर्व पूजित सिंहवाह नमस्तुभ्यं सर्वान् रोगान् निवारय। कृपाणफलकाहस्त त्रिशूलिन् वरदायक गरलातिगरलास्य गदान्मे नाशयाखिलान् स्वरभानो सर्पवदन सुधाकर विमर्दन सुरासुरवरस्तुत्य सर्वदा त्वं प्रसीद मे इति सम्प्रार्थितो राहु दुष्टस्थानगतोऽपि वा सुप्रीतो जायते तस्य सर्वान् रोगान् विनाशयेत् विषान्न जायते भीतिः महारोगस्य का कथा सर्वान् कामान् वाप्नोति नष्टं राज्यमवाप्नुयात्। एवं पठेदनुदिनं स्तवराजमेतं मत्यः प्रसन्नहृदयो विजितेन्द्रियो यः आरोग्यमायुरतुलं लभते सुपुत्रान् सर्वे ग्रहा विषमगः सुरप्ति प्रसन्नः। ॐ शनैश्चरः स्वधाकारे छायाभूसूर्यनन्दनः मार्तण्डजो यमः सौरिः पङ्गुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णो जनद्युते द्वादशैस्तानि नामानि त्रिसन्ध्यं यः पठेन्नरः तस्य पीडां न चैवाहं करिष्यामि न संशयः गोचरे जन्मलग्ने च वाप्स्वन्तर्दशासु च। ॐ अस्य श्री राहुस्तोत्रमहामन्त्रस्य वामदेव ऋषिः अनुष्टुप् छन्दः राहुर्देवता राहुप्रसाद सिद्ध्यर्थे पाठे विनियोगः। कश्यप उवाच शृण्वन्तु मुनयः सर्वे राहुप्रीति करं स्तवं सर्वरोगप्रशमनं विषभीति हरं परं सर्वसम्पत्करं चैव गुह्यमेतदनुत्तमम् आदरेण प्रवक्ष्यामि
श्रूयतामवधानतः। राहु सूर्यरिपुश्चैव विषज्वाले भयाननः। सुधांशुवैरिः श्यामात्मा विष्णुचक्राहितो बले। भुजगेशस्तीक्ष्णदष्टः क्रूरकर्मा ग्रहाधिपः। 12 नामानि नित्यं यो नियतः पठेत्। जपत्वा तु प्रतिमां रम्यां शीशजां मासु सुस्थितां। नीलैर्गन्धाक्षतः पुष्पैः भक्त्या सम्पूज्य यत्नतः। विधिना वह्निमादाय दुर्वान् आज्याहुतिः क्रमात्। तन्मन्त्रेणैव जुहुयात् यावदष्टोत्तरं शतम्। उत वैवं भक्तिमान् राहुं प्रार्थयेत् ग्रहनायकम्। सर्वापद्वी निवृत्त्यर्थं प्राञ्जलिः प्रणतो नरः। राहु करालवदन रविचन्द्रभयङ्कर। तमोरूप नमस्तुभ्यं प्रसादं कुरु सर्वदा। सिंहिकासुत सूर्यारे सिद्धगन्धर्वपूजित। सिंहवाह नमस्तुभ्यं सर्वान् रोगान् निवारय। कृपाणफलकाहस्त त्रिशूलिन् वरदायक। गरलातिगरलास्य गदान्मे नाशयाखिलान्। स्वरभानो सर्पवदन सुधाकर विमर्दन। सुरासुरवरस्तुत्य सर्वदा त्वं प्रसीद मे। इति सम्प्रार्थितो राहु दुष्टस्थानगतोऽपि वा। सुप्रीतो जायते तस्य सर्वान् रोगान् विनाशयेत्। विषान्न जायते भीतिः महारोगस्य का कथा। सर्वान् कामान् वाप्नोति नष्टं राज्यमवाप्नुयात्। एवं पठेदनुदिनं स्तवराजमेतम्। मत्यः प्रसन्नहृदयो विजितेन्द्रियो यः। आरोग्यमायुरतुलं लभते सुपुत्रान्। सर्वे ग्रहा विषमगः सुरप्ति प्रसन्नः। ॐ शनैश्चरः स्वधाकारे छायाभूसूर्यनन्दनः। मार्तण्डजो यमः सौरिः पङ्गुश्च ग्रहनायकः। ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णो जनाद्युते। 12 नामानि त्रिसन्ध्यं यः पठेन्नरः। तस्य पीडां न चैवाहं करिष्यामि न संशयः। गोचरे जन्मलग्ने च वाप्स्वन्तर्दशासु च। ॐ अस्य श्री राहुस्तोत्रमहामन्त्रस्य वामदेव ऋषिः अनुष्टुप् छन्दः। राहुर्देवता राहुप्रसादसिद्ध्यर्थे पाठे विनियोगः। कश्यप उवाच शृण्वन्तु मुनयः सर्वे राहुप्रीतिकरं स्तवं। सर्वरोगप्रशमनं विषभीतिहरं परं। सर्वसम्पत्करं चैव गुह्यमेतदनुत्तमम्। आदरेण प्रवक्ष्यामि श्रूयतामवधानतः। राहु सूर्यरिपुश्चैव विषज्वाले भयाननः। सुधांशुवैरिः श्यामात्मा विष्णुचक्राहितो बले। भुजगेशस्तीक्ष्णदष्टः क्रूरकर्मा ग्रहाधिपः। 12 नामानि नित्यं यो नियतः पठेत्। जपत्वा तु प्रतिमां रम्यां शीशजां मासु सुस्थितां। नीलैर्गन्धाक्षतः पुष्पैः भक्त्या सम्पूज्य यत्नतः। विधिना वह्निमादाय दुर्वान् आज्याहुतिः क्रमात्। तन्मन्त्रेणैव जुहुयात् यावदष्टोत्तरं शतम्। उत वैवं भक्तिमान् राहुं प्रार्थयेत् ग्रहनायकम्। सर्वापद्वी निवृत्त्यर्थं प्राञ्जलिः प्रणतो नरः। राहु करालवदन रविचन्द्रभयङ्कर। तमोरूप नमस्तुभ्यं प्रसादं कुरु सर्वदा। सिंहिकासुत सूर्यारे सिद्धगन्धर्वपूजित। सिंहवाह नमस्तुभ्यं सर्वान् रोगान् निवारय। कृपाणफलकाहस्त
त्रिशूलिन्वरदायक गरलातिगरलाश्य गदान्मे नाशयाखिलान् स्वरभानो सर्पवदन सुधाकर विमर्दन सुरासुरवरस्तुत्य सर्वदा त्वं प्रसीद मे इति सम्प्रार्थितो राहु दुष्टस्थानगतोऽपि वा सुप्रीतो जायते तस्य सर्वान् रोगान् विनाशयेत् विषान्न जायते भीतिः महारोगस्य का कथा सर्वान् कामान् वाप्नोति नष्टं राज्यमवाप्नुयात् एवं पठेदनुदिनं स्तवराजमेतं मत्यः प्रसन्नहृदयो विजितेन्द्रियो यः आरोग्यमायुरतुलं लभते सुपुत्रान् सर्वे ग्रहा विषमगः सुरप्ति प्रसन्नः ॐ शनैश्चरः स्वधाकारे छायाभूसूर्यनन्दनः मार्तण्डजो यमः सौरिः पङ्गुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णो जनाद्युते द्वादशस्तानि नामानि त्रिसन्ध्यं यः पठेन्नरः तस्य पीडां न चैवाहं करिष्यामि न संशयः गोचरे जन्मलग्ने च वाप्स्वन्तर्दशासु च ॐ अस्य श्री राहुस्तोत्रमहामन्त्रस्य वामदेव ऋषिः अनुष्टुप् छन्दः राहुर्देवता राहुप्रसादसिद्ध्यर्थे पाठे विनियोगः कश्यप उवाच शृण्वन्तु मुनयः सर्वे राहुप्रीतिकरं स्तवं सर्वरोगप्रशमनं विषभीतिहरं परं सर्वसम्पत्करं चैव गुह्यमेतदनुत्तमम् आदरेण प्रवक्ष्यामि श्रूयतामवधानतः राहु सूर्यरिपुश्चैव विषज्वाले भयाननः सुधांशुवैरिः श्यामात्मा विष्णुचक्राहितो बले भुजगेशस्तीक्ष्णदष्टः क्रूरकर्मा ग्रहाधिपः द्वादशैस्तानि नामानि नित्यं यो नियतः पठेत् जपत्वा तु प्रतिमां रम्यां शीशजां मासु सुस्थितां नीलैर्गन्धाक्षतः पुष्पैः भक्त्या सम्पूज्य यत्नतः विधिना वह्निमादाय दुर्वान्नाज्याहुतिः क्रमात् तन्मन्त्रेणैव जुहुयात् यावदष्टोत्तरं शतम् उत वैवं भक्तिमान् राहुं प्रार्थयेत् ग्रहनायकं सर्वापद्वी निवृत्त्यर्थं प्राञ्जलिः प्रणतो नरः राहु करालवदन रविचन्द्रभयङ्कर तमोरूप नमस्तुभ्यं प्रसादं कुरु सर्वदा सिंहिकासुतसूर्यारे सिद्धगन्धर्वपूजित सिंहवाह नमस्तुभ्यं सर्वान् रोगान् निवारय कृपाणफलकाहस्त त्रिशूलिन्वरदायक गरलातिगरलाश्य गदान्मे नाशयाखिलान् स्वरभानो सर्पवदन सुधाकर विमर्दन सुरासुरवरस्तुत्य सर्वदा त्वं प्रसीद मे इति सम्प्रार्थितो राहु दुष्टस्थानगतोऽपि वा सुप्रीतो जायते तस्य सर्वान् रोगान् विनाशयेत् विषान्न जायते भीतिः महारोगस्य का कथा सर्वान् कामान् वाप्नोति नष्टं राज्यमवाप्नुयात् एवं पठेदनुदिनं स्तवराजमेतं मत्यः प्रसन्नहृदयो विजितेन्द्रियो यः आरोग्यमायुरतुलं लभते सुपुत्रान् सर्वे ग्रहा विषमगः सुरप्ति प्रसन्नः ॐ शनैश्चरः स्वधाकारे छायाभूसूर्यनन्दनः मार्तण्डजो यमः सौरिः पङ्गुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णो जनाद्युते द्वादशैस्तानि नामानि
त्रिसन्ध्यं यः पठेन्नरः तस्य पीडां न चैवाहं करिष्यामि न संशयः गोचरे जन्मलग्ने च वाप्स्वन्तर्दशासु च। ॐ अस्य श्री राहुस्तोत्र महामन्त्रस्य वामदेव ऋषिः अनुष्टुप् छन्दः राहुर्देवता राहुप्रसाद सिद्ध्यर्थे पाठे विनियोगः। कश्यप उवाच शृण्वन्तु मुनयः सर्वे राहुप्रीति करं स्तवं सर्वरोगप्रशमनं विषभीति हरं परं सर्वसम्पत्करं चैव गुह्यमे तदनुत्तमम् आदरेण प्रवक्ष्यामि श्रूयतामवधानतः। राहु सूर्यरिपुश्चैव विषज्वाले भयाननः सुधांशुवैरिः श्यामात्मा विष्णुचक्राहितो बले भुजगेशस्तीक्ष्णदष्टः क्रूरकर्मा ग्रहाधिपः द्वादशैस्तानि नामानि नित्यं यो नियतः पठेत् जपत्वा तु प्रतिमां रम्यां शीशजां मासु सुस्थितां नीलैर्गन्धाक्षतः पुष्पैः भक्त्या सम्पूज्य यत्नतः विधिना वह्निमादाय दुर्वान् आज्याहुतिः क्रमात् तन्मन्त्रेणैव जुहुयात् यावदष्टोत्तरं शतम् उत वैवं भक्तिमान् राहुं प्रार्थयेत् ग्रहनायकं सर्वापद्वी निवृत्त्यर्थं प्राञ्जलिः प्रणतो नरः। राहु करालवदन रविचन्द्र भयङ्कर तमोरूप नमस्तुभ्यं प्रसादं कुरु सर्वदा। सिंहिकासुत सूर्यारे सिद्धगन्धर्व पूजित सिंहवाह नमस्तुभ्यं सर्वान् रोगान् निवारय। कृपाणफलकाहस्त त्रिशूलिन् वरदायक गरलातिगरलास्य गदान्मे नाशयाखिलान् स्वरभानो सर्पवदन सुधाकर विमर्दन सुरासुरवरस्तुत्य सर्वदा त्वं प्रसीद मे इति सम्प्रार्थितो राहु दुष्टस्थान् गतोऽपि वा सुप्रीतो जायते तस्य सर्वान् रोगान् विनाशयेत्। विषान्न जायते भीतिः महारोगस्य का कथा सर्वान् कामान् वाप्नोति नष्टं राज्यमवाप्नुयात्। एवं पठेदनुदिनं स्तवराजमेतं मत्यः प्रसन्नहृदयो विजितेन्द्रियो यः आरोग्यमायुरतुलं लभते सुपुत्रान् सर्वे ग्रहा विषमगः सुरप्ति प्रसन्नः। ॐ शनैश्चरः स्वधाकारे छायाभूसूर्यनन्दनः मार्तण्डजो यमः सौरिः पङ्गुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णो जनाद्युते द्वादशैस्तानि नामानि त्रिसन्ध्यं यः पठेन्नरः तस्य पीडां न चैवाहं करिष्यामि न संशयः गोचरे जन्मलग्ने च वाप्स्वन्तर्दशासु च। ॐ अस्य श्री राहुस्तोत्र महामन्त्रस्य वामदेव ऋषिः अनुष्टुप् छन्दः राहुर्देवता राहुप्रसाद सिद्ध्यर्थे पाठे विनियोगः। कश्यप उवाच शृण्वन्तु मुनयः सर्वे राहुप्रीति करं स्तवं सर्वरोगप्रशमनं विषभीति हरं परं सर्वसम्पत्करं चैव गुह्यमे तदनुत्तमम् आदरेण प्रवक्ष्यामि श्रूयतामवधानतः। राहु सूर्यरिपुश्चैव विषज्वाले भयाननः सुधांशुवैरिः श्यामात्मा विष्णुचक्राहितो बले भुजगेशस्तीक्ष्णदष्टः क्रूरकर्मा ग्रहाधिपः द्वादशैस्तानि नामानि नित्यं यो नियतः पठेत् जपत्वा तु प्रतिमां रम्यां
शीशजां मासु सुस्थितां नीलैर्गन्धाक्षतः पुष्पैः भक्त्या सम्पूज्य यत्नतः विधिना वह्निमादाय दुर्वान्नाज्याहुतिः क्रमात् तन्मन्त्रेणैव जुहुयात् यावदष्टोत्तरं शतम् उत वैवं भक्तिमान् राहुं प्रार्थयेत् ग्रहनायकं सर्वा पदवी निवृत्त्यर्थं प्राञ्जलिः प्रणतो नरः राहु करालवदन रविचन्द्र भयङ्कर तमोरूप नमस्तुभ्यं प्रसादं कुरु सर्वदा सिंहिकासुत सूर्यारे सिद्धगन्धर्व पूजित सिंहवाह नमस्तुभ्यं सर्वान् रोगान् निवारय कृपाणफलकाहस्त त्रिशूलिन् वरदायक गरलातिगरलास्य गदान्मे नाशयाखिलान् स्वरभानो सर्पवदन सुधाकर विमर्दन सुरासुरवरस्तुत्य सर्वदा त्वं प्रसीद मे इति सम्प्रार्थितो राहु दुष्टस्थानगतोऽपि वा सुप्रीतो जायते तस्य सर्वान् रोगान् विनाशयेत् विषान्न जायते भीतिः महारोगस्य का कथा सर्वान् कामान् वाप्नोति नष्टं राज्यमवाप्नुयात् एवं पठेदनुदिनं स्तवराजमेतं मत्यः प्रसन्नहृदयो विजितेन्द्रियो यः आरोग्यमायुरतुलं लभते सुपुत्रान् सर्वे ग्रहा विषमगः सुरप्ति प्रसन्नः ॐ शनैश्चरः स्वधाकारी छायाभूसूर्यनन्दनः मार्तण्डजो यमः सौरिः पङ्गुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णो जनाद्युते द्वादशैस्तानि नामानि त्रिसन्ध्यं यः पठेन्नरः तस्य पीडां न चैवाहं करिष्यामि न संशयः गोचरे जन्मलग्ने च वाप्स्वन्तर्दशासु च ॐ अस्य श्री राहुस्तोत्रमहामन्त्रस्य वामदेव ऋषिः अनुष्टुप् छन्दः राहुर्देवता राहुप्रसादसिद्ध्यर्थे पाठे विनियोगः कश्यप उवाच शृण्वन्तु मुनयः सर्वे राहुप्रीतिकरं स्तवं सर्वरोगप्रशमनं विषभीतिहरं परं सर्वसम्पत्करं चैव गुह्यमेतदनुत्तमम् आदरेण प्रवक्ष्यामि श्रूयतामवधानतः राहु सूर्यरिपुश्चैव विषज्वाले भयाननः सुधांशुवैरिः श्यामात्मा विष्णुचक्राहितो बले भुजगेशस्तीक्ष्णदष्टः क्रूरकर्मा ग्रहाधिपः द्वादशैस्तानि नामानि नित्यं यो नियतः पठेत् जपत्वा तु प्रतिमां रम्यां शीशजां मासु सुस्थितां नीलैर्गन्धाक्षतः पुष्पैः भक्त्या सम्पूज्य यत्नतः विधिना वह्निमादाय दुर्वान्नाज्याहुतिः क्रमात् तन्मन्त्रेणैव जुहुयात् यावदष्टोत्तरं शतम् उत वैवं भक्तिमान् राहुं प्रार्थयेत् ग्रहनायकं सर्वा पदवी निवृत्त्यर्थं प्राञ्जलिः प्रणतो नरः राहु करालवदन रविचन्द्र भयङ्कर तमोरूप नमस्तुभ्यं प्रसादं कुरु सर्वदा सिंहिकासुत सूर्यारे सिद्धगन्धर्व पूजित सिंहवाह नमस्तुभ्यं सर्वान् रोगान् निवारय कृपाणफलकाहस्त त्रिशूलिन् वरदायक गरलातिगरलास्य गदान्मे नाशयाखिलान् स्वरभानो सर्पवदन सुधाकर विमर्दन सुरासुरवरस्तुत्य सर्वदा त्वं प्रसीद मे इति सम्प्रार्थितो राहु दुष्टस्थानगतोऽपि वा सुप्रीतो जायते तस्य सर्वान् रोगान् विनाशयेत्
विषान्न जायते भीतिः महारोगस्य का कथा सर्वान् कामान् वाप्नोति नष्टं राज्यमवाप्नुयात् एवं पठेदनुदिनं स्तवराजमेतं मर्त्यः प्रसन्नहृदयो विजितेन्द्रियो यः आरोग्यमायुरतुलं लभते सुपुत्रान् सर्वे ग्रहा विषमगः सुरप्ति प्रसन्नः। ॐ शनैश्चरः स्वधाकारी छायाभूसूर्यनन्दनः मार्तण्डजो यमः सौरिः पङ्गुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णो जनाद्युते द्वादशस्तानि नामानि त्रिसन्ध्यं यः पठेन्नरः तस्य पीडां न चैवाहं करिष्यामि न संशयः गोचरे जन्मलग्ने च वाप्स्वन्तर्दशासु च। ॐ अस्य श्री राहुस्तोत्रमहामन्त्रस्य वामदेव ऋषिः अनुष्टुप् छन्दः राहुर्देवता राहुप्रसादसिद्ध्यर्थे पाठे विनियोगः। कश्यप उवाच शृण्वन्तु मुनयः सर्वे राहुप्रीतिकरं स्तवं सर्वरोगप्रशमनं विषभीतिहरं परं सर्वसम्पत्करं चैव गुह्यमेतदनुत्तमम् आदरेण प्रवक्ष्यामि श्रूयतामवधानतः। राहु सूर्यरिपुश्चैव विषज्वाले भयाननः सुधांशुवैरिः श्यामात्मा विष्णुचक्राहितो बले भुजगेशस्तीक्ष्णदष्टः क्रूरकर्मा ग्रहाधिपः द्वादशैस्तानि नामानि नित्यं यो नियतः पठेत् जपत्वा तु प्रतिमां रम्यां शीशजां मासु सुस्थितां नीलैर्गन्धाक्षतः पुष्पैः भक्त्या सम्पूज्य यत्नतः विधिना वह्निमादाय दुर्वान्नाज्याहुतिः क्रमात् तन्मन्त्रेणैव जुहुयात् यावदष्टोत्तरं शतम् उत वैवं भक्तिमान् राहुं प्रार्थयेत् ग्रहनायकं सर्वापद्वी निवृत्त्यर्थं प्राञ्जलिः प्रणतो नरः। राहु करालवदन रविचन्द्रभयङ्कर तमोरूप नमस्तुभ्यं प्रसादं कुरु सर्वदा। सिंहिकासुत सूर्यारे सिद्धगन्धर्वपूजित सिंहवाह नमस्तुभ्यं सर्वान् रोगान् निवारय। कृपाणफलकाहस्त त्रिशूलिन् वरदायक गरलातिगरलास्य गदान्मे नाशयाखिलान् स्वरभानो सर्पवदन सुधाकर विमर्दन सुरासुरवरस्तुत्य सर्वदा त्वं प्रसीद मे इति सम्प्रार्थितो राहु दुष्टस्थान् गतोऽपि वा सुप्रीतो जायते तस्य सर्वान् रोगान् विनाशयेत्। विषान्न जायते भीतिः महारोगस्य का कथा सर्वान् कामान् वाप्नोति नष्टं राज्यमवाप्नुयात् एवं पठेदनुदिनं स्तवराजमेतं मर्त्यः प्रसन्नहृदयो विजितेन्द्रियो यः आरोग्यमायुरतुलं लभते सुपुत्रान् सर्वे ग्रहा विषमगः सुरप्ति प्रसन्नः। ॐ शनैश्चरः स्वधाकारी छायाभूसूर्यनन्दनः मार्तण्डजो यमः सौरिः पङ्गुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णो जनाद्युते द्वादशैस्तानि नामानि त्रिसन्ध्यं यः पठेन्नरः तस्य पीडां न चैवाहं करिष्यामि न संशयः गोचरे जन्मलग्ने च वाप्स्वन्तर्दशासु च। ॐ अस्य श्री राहुस्तोत्रमहामन्त्रस्य वामदेव ऋषिः अनुष्टुप् छन्दः राहुर्देवता राहुप्रसादसिद्ध्यर्थे
पाठे विनियोगः। कश्यप उवाच शृण्वन्तु मुनयः सर्वे राहुप्रीतिकरं स्तवम् सर्वरोगप्रशमनं विषभीतिहरं परम् सर्वसम्पत्करं चैव गुह्यमेतदनुत्तमम् आदरेण प्रवक्ष्यामि श्रूयतामवधानतः। राहु सूर्यरिपुश्चैव विषज्वाले भयाननः सुधांशुवैरिः श्यामात्मा विष्णुचक्राहितो बले भुजगेशस्तीक्ष्णदष्टः क्रूरकर्मा ग्रहाधिपः द्वादशैस्तानि नामानि नित्यं यो नियतः पठेत् जपत्वा तु प्रतिमां रम्यां शीशजां मासु सुस्थितां नीलैर्गन्धाक्षतः पुष्पैः भक्त्या सम्पूज्य यत्नतः विधिना वह्निमादाय दुर्वान्नाज्याहुतिः क्रमात् तन्मन्त्रेणैव जुहुयात् ध्यावदष्टोत्तरं शतम् उत वैवं भक्तिमान् राहुं प्रार्थयेत् ग्रहनायकं सर्वापद्वी निवृत्त्यर्थं प्राञ्जलिः प्रणतो नरः। राहु करालवदन रविचन्द्र भयङ्कर तमोरूप नमस्तुभ्यं प्रसादं कुरु सर्वदा। सिंहिकासुत सूर्यारे सिद्धगन्धर्व पूजित सिंहवाह नमस्तुभ्यं सर्वान् रोगान् निवारय। कृपाणफलकाहस्त त्रिशूलिन् वरदायक गरलातिगरलास्य गदान्मे नाशयाखिलान्। स्वरभानो सर्पवदन सुधाकर विमर्दन सुरासुरवरस्तुत्य सर्वदा त्वं प्रसीद मे इति सम्प्रार्थितो राहु दुष्टस्थान् गतोऽपि वा सुप्रीतो जायते तस्य सर्वान् रोगान् विनाशयेत्। विषान्न जायते भीतिः महारोगस्य का कथा सर्वान् कामान् वाप्नोति नष्टं राज्यमवाप्नुयात्। एवं पठेदनुदिनं स्तवराजमेतं मत्यः प्रसन्नहृदयो विजितेन्द्रियो यः आरोग्यमायुरतुलं लभते सुपुत्रान् सर्वे ग्रहा विषमगः सुरप्ति प्रसन्नः।